श्री हरये नमः श्री हरये नमः गोपिका जीवन स्मरणम् मैत्रेय उवाचे सजेवमुत्सल्लमना उरुक्रमे कृतावनामः प्रगजो त्रिविष्टवम् सहस्रशीर्षापि ततो गरुत्मदा मधूर्वनम् प्रत्यधिदृक्षया गतः सवीधिया योगविपाकतीव्रजा हृत्पद्मगोचे स्फुरितम् तडित्प्रभम् तिरोहितम् सहसैवोपलक्ष्ये भगिस्थितम् तदवस्थम् ददर्शे तद्दर्शनेनागत सत्त्वसहाक्षितौ अवन्दताङ्गम् विनमय्य दण्डवत् प्रपश्यन् प्रपिबन् निवार्पकः चुम्बन् निवास्येन भुजेति वाश्लेषन् मे सतम् विवक्षन्त मदद्विदम् हरिः ज्ञात्वास्य सर्वस्त्यज हृद्यवस्थितः कृताञ्जलिम् ब्रह्मवदेन कम्बुना पस्पर्शपालम् कृपया कपोले सवितदैव प्रतिपादितम् चिरम् दैवीम् प्रति परिज्ञातपदात्मनिर्णयः तम् भक्तिभावो अभ्यगृणत् अभ्यगृणादसत्वरम् परिश्रुतो ऋश्रवसं ध्रुवक्षितिः ध्रुव उवाचे योऽन्तः प्रविश्य ममवाच विमां प्रसुप्तां सञ्जीवयव्यखिलशक्तिधरस्वधाम्ना अन्यां सहस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव भगवन्निदमात्मसङ्ख्या मायाख्ययोर्गुणया महदात्यशेषम् सृष्ट्वाणुविश्य पुरुषस्ततसद्गुणेषु नानेव दारुषु विभावसु विभासि त्वद्दत्तजावजनजेदमचष्टविश्वम् सुप्तप्रबुद्धजीवनाथ भवत्प्रपन्नः तस्यापवर्ग्यशरणम् तव पादमूलम् विस्मर्यते कृतविदा कथम् आर्तबन्धो नूनम् विमुष्टमदयस्तव मायजाते ये त्वाम् भवाप्यज विमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुम् कुणवपो कुणपोपभोग्यमिच्छन्ति यत्स्पर्शजम् निरजेऽपि नृणाम् या निर्वृतिस्तनुभृतम् तव पादपद्मध्यानात् भवज्जनकथा श्रवणेन वा स्यात् सा ब्रह्मणी स्वमहिमन्यपि नाथमाभूत् किं त्वं तकासि लुलितात् पततां विमानात् भक्तिं मुहुः प्रवहतां त्वदि मे प्रसङ्गः भूयादनन्दमहताम् अमलासजानाम् येनां दशोल्बणमुरुद्व्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृतपानमन्तः तेन स्मरं त्यतितरं त्रिजमीशमर्त्यम् ये चान्वदसुतसुहृद्गृहवित्तदाराः ये त्वज्जनाभा भवदीयपदारविन्दसौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः त्रियङ्नगद्विजसरीसृपदेवदैत्यमर्त्यादिभिः परिचितम् सवसद्विशेषम् रूपम् स्थविष्ठमजते मगदाद्यनेकम् नादः परम् परमवेब्दिनयत्रवादः कल्पान्तगेददखिलम् जठरेण गृह्णन् शेदे पुमान् सदृगानन्दसखस्तदङ्के यन्नापि सिन्धुर्घकाञ्चनलोकपद्मगर्भेद्युमाम् भगवते प्रणतोऽस्मि तस्मै तम् नित्यमुक्तपरिशुद्धविवृद्ध आत्मा कूटस्थ आदिपुरुषो भगवान् त्रधीशः यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या द्रष्टा स्थितावधिमखो व्यतिरिक्तगास्ये यस्मिन् विरुद्धगतयो ह्यनिसम्पतन्ति विद्यादजो विविधशक्तज आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाद्यमानन्दमात्रमविकारमहम् प्रपद्ये सत्याशिषो हि भगवन्तव पादपद्ममासीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमन्ये भगवन् परिपाति दीनान् वा श्रीव वत्सकमनुग्रहकातरोऽस्मानि मैत्रेय उवाचे अथाभिष्टुतजेवं नैव सत्सङ्कल्पेन धीमता वृत्यानुरक्तो भगवान् प्रतिनं त्येदमब्रवीत् श्रीभगवानुवाचे वेदाकं ते व्यवसितं हृदि राजन्यपालकाः तत्प्रगच्छामि भद्रं ते दुरापम् अपि सुवृता नान्येरधिष्ठितं भद्रे यद्ब्राजिष्णुं ध्रुवक्षिति यत्र गृहक्षताराणां ज्योतिषां चक्रवाहितं मेढ्यां गोचक्र
बलवत्स्तास्तु परस्ताद् कल्पवासीनां धर्मोऽग्नि कश्यप शुक्रो मुनयो ये वनौघसः तरं दक्षिणी कृत्य भ्रमन्तो यत्सतारगाः प्रस्थिते तु वनं पित्रा दत्त्वा गां दनुपसंशयः षट्त्रिंशद्वर्षसाहस्रं रक्षिता अव्यागतिं द्विजः तद्भ्रातर्युत्तमे नष्टे मृगजायां तु तन्मनाः अन्वेषं तीवनं माता तावाग्निं सा प्रवेक्षति इष्ट्वापं यज्ञहृदयं यज्ञैः पुष्कलदक्षिणैः भुक्त्वा चेगाचिटः सत्या अन्ते मां संस्मरिष्यसि ततोऽगं दासि मत्स्थानं सर्वलोकनमस्कृतम् उपरिष्टात् ऋषिभ्यस्त्वं यतो नावर्तते गतः मैत्रेय उवाच इत्यर्चितस्त भगवान् अतिथिश्चाप्तनः पदं दानस्य पश्यतो दामः समगात् गरुडध्वजः सोऽपि सङ्कल्पजं विष्णोः पादसेवोपमा उपसादितं प्राप्य सङ्कल्पनिर्वाणं नातिप्रीतोऽभ्यगात्पुरं विदुर उवाच सुदुर्लभं यत्परमं पदं हरेः माजाविनस्तच्चरणार्चनार्जितं लब्ध्वाप्यसिद्धार्थमिवेकजन्मना कथं स्वमात्मानम् अमन्यतार्थवित् मैत्रेय उवाच मातुःसपत्न्या वाग्बणी वाग्बाणैः हृदि विद्धस्तु तान् स्मरन् ने नैच्छन्मुक्तिपतेर्मुक्तिम् तस्मात् तापम् उपेजिवानि ध्रुव उवाच समाधिनानैक भवेन यत्पदम् विदुःसानन्दादय ऊर्ध्वरे ततः मासैरकम् षड्भिरमुष्यपादयोः छायामुपीत्यापगतः पृथङ्मतिः अगोपत ममानाप्त्यं मन्दभाग्यस्य पश्यते भवच्छिदः पादमूलं गत्वा याचे इदं तवत् मतिर्विदूषिता देवीः पदब्धिः असहिष्णुभिः यो नारदवदस्तथ्यं नाग्राहिषमसत्तमः देवीः माजाम् उपाश्रित्येन् प्रसुप्तजीव भिन्नदृक् तप्ये द्वितीये प्रसति भ्रातृभ्रातृव्यहृद्विजा मयेतत्प्रार्थितं व्यर्थं जिगत्सेव गता जुषी प्रसाद्ये जगदात्मानं तपसा दुष्प्रसादनं भवच्छिदमजाचेहं भवं भाग्यविवर्जितः स्वराज्यं यच्छतो मौढ्यात्मानो मे भिक्षितो मतेगे ईश्वराक्षीणपुण्येन फलिः काराणि वादनः मैत्रेय उवाच न वै मुकुन्दस्य पदारविन्दयोः रजोजुषस्तादपवादृशा जनाः वाञ्छं त्रितव्यास्य मृते अर्थमानिने अर्थमात्मनः यदृच्छजारब्धमनः समृद्धयः आकर्ण्यात्पदमाचान्तं सम्पर्यप्ति यथा कृतं राजानश्रद्धते भद्रम् अभद्रस्य कुतो ममे शब्दाय वाक्यं देवर्षेय हर्षवेगेण दर्शितः वार्ताकर्तुरधिप्रीतोकारम् प्रातान्महाथनम् सदस्वम् रथमारुह्येकार्तस्वरपरिष्कृतम् ब्राह्मणैः कुलवृद्धैश्च पर्यस्तो अमात्यपंसिभिः सङ्गतुन्तु विनादेन ब्रह्मघोषेण वेणुभिः निश्चक्राम पुरातूर्णम् आत्मजाभीक्षणोत्सुकः सुनीतिः सुरजिश्चास्येगे महिष्यौ रुक्मभूषिते आरुह्ये शिबिकम् सार्धम् उत्तमेनाभिजग्मदुः तम् दृष्टोपवनाभ्याचिकाचान्तम् तरसारथात् अवरुह्य नृपस्तूर्णम् गासाद्य प्रेम विह्वलः परिरेभेङ्कजम् दोर्भ्याम् दीर्घोत्कण्ठमनाश्वसन् विश्वक्सेनाङ्घ्रिसंस्पर्जगताशेषाघबन्धनम् अथः दीघ्रम् मुहुर्मूर्ध्नि शीतेः नयनवारिभिः स्नापयामास तनयम् जातोत्तापवनोरथग अभिनन्द्ये विदुःपादो आशीर्भिः चापि मन्द्रितः नणाम मातरौ शीष्टा सत्कृतः सज्जनाग्रणीः सुरुचिस्तं समुत्थाप्येपादापनतमद्भगम् परिचय परिष्वज्याः जीवेति बाष्पगद्गदजाखिरा यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमापैव स्वयम् उत्तमश्चे ध्रुवश्चोभुवन्योन्यम् प्रेम विह्वलौ अङ्गसङ्गादुत्पुलकौ अस्रौघम् मुहुरूहतुः सुनीति अस्य राज रज जननी प्राणेभ्योऽपि प्रियं सुतम् उपगुह्ये जहावातिं त्वदङ्गस्पर्शनिर्मृता
पजस्तनाभ्यां दुस्रावणेत्रजिहि सलिलेहि शिवेहि तदाभिषिच्यमानाभ्यां वीरवीरसुवो मुगो ताहं वसं सुर्जनाराध्यं दिष्ट्याथे पुत्रकार्तिक प्रतिलब्धश्चिरं नष्टो रक्षिता मण्डलं धुरः अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिक यदनुध्यायिनो धीरः मृत्युं जिग्रहो सुदुर्जयं लाल्यमानं जनैरेवं ध्रुवं सभ्रातरं नृभः आरोप्य करिणीं गृष्टगा स्तूयमानो विशत्पुरं तत्र ोपसंक्लिप्तैः असन्मखदतोरणैः सबृन्दैः कदलीस्तं देहि पूगवोदे च तद्विधिः चूतपल्लववासस्रं मुक्तादामपिलं दिविः उपस्कृतं प्रतिद्वारं नपां कुम्भैः सदीपकैः प्राकारैः गोपुराकारैः शातकुम्भे परिच्छदैः सर्वतोलङ्कृतं श्रीमते विमानशिखरद्युभिः मृष्टदत्वर रथ्याष्टमार्गं चन्दनदर्चितं लाजाक्षिः पुष्पवल पुष्पबलैः तण्डुलैः बलिभिः युतं ध्रुवाच पतिदृष्टा हि तत्रात्र पुरस्त्रियः सिद्धार्थाक्षत दध्यम्भो दूर्वा पुष्पफलानि च उपजक्रुः भृगं जान वात्सल्याद् आशिरसतीः शृण्वं तद्वल्गुगीतानि प्राविशत् भवनं पितुः नखापणिं प्रातमये सतस्मिन् भवनोत्तमे गेये लालितो नितरम् पित्रागान्यवसत् दिवि देववत् पजपेनणि भाष्यया दां तारुक्मपरिच्छदाः आसनानि महार्घाणि यत्र रहुक्मा उपस्कराः यत्र स्फटिकगुड्येषु महामारगतेषु च मणिप्रदीपा आभान्ति ललनारत्नसंयुताः उद्यानानि च रम्याणि विचित्रैः अमरद्रुमैः कूजविहङ्गमिथुनैः गाजन्मत्तमधुव्रतैः वाप्यो वैधूर्यसोपानः पद्मोत्पलकुमुद्वती हंसकारण्डवकुलैः दुष्टः चक्राह्वसारसैः उत्तानपादो राजऋषिः प्रभावं तनयस्येतं श्रुत्वा दृष्ट्वाद्भुजतमं प्रभेदे विस्मयं परं वीक्षोडवयसं तञ्ज प्रकृतीनां दसम्मतम् अनुरक्तप्रदं राजा ध्रुवं चक्रे भुवः पतिम् आत्मानं च प्रवेशम् आकलय्य विशाम्पतिः वनं विरक्तः प्रातिष्ठत् निमृशन्नात्मनो गतिम् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणम्।